अभिवादये अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। प्रतीक्षमाणं साधारणार्थसङ्कल्पपत्रं भवेद् अद्य प्रस्तुतम्। वित्तमन्त्रिपदासीना निर्मला सीतारामन्वर्या अद्य स्वपक्षतः अष्टमम् अर्थसङ्कल्पपत्रं प्रस्तोतुमस्ति सिद्धा। मोदी प्रशासनस्य तृतीय कार्यकालावधौ प्रथमं पूर्णम् अर्थसङ्कल्पपत्रं स्यात् एतत्। दिल्ल्यां विधानसभा निर्वाचनात् पूर्वम् आम आदमी पार्टी इत्यस्मिन् दले आघातः। दलस्य 7 विधायकाः युगपत् प्रदत्तवन्तः त्यागपत्रं। भ्रष्टाचारसंलग्नतार्थमेते अधिक्षिप्तवन्तः केजरीवाल प्रशासनम्। दिल्ल्यां जायमानमस्ति निर्वाचनपरं सवेगं प्रचारम्। अमितशाहः अद्य निर्वाचनसभात्रयं सम्बोधयेत्। प्रियंका गान्धी अथ आपदलीयाः अन्ये अपि नेतारः भवेयुः अद्य निर्वाचनप्रचारसङ्गरे। महाकुम्भे सम्पादितपुण्यावगाहनानां जनानां संख्या 31 कोटितः अपि जाता अधिका। अद्य उपराष्ट्रपतिः जगदीप धनखडवर्यः विदध्यात् पुण्यावगाहनम्। 73 देशानां राजनयसम्बद्धाः अपि कुर्युः अद्य एव पुण्यावगाहनं तत्र सङ्गमतटे। अथ क्रिकेट क्रीडायाः 20-20 प्रारूपपरायाः पञ्चस्पर्धासमन्वितायाः शृङ्खलायाः चतुर्थी स्पर्धा ह्यः पुणेनगरे इंग्लैण्ड्दलविरुद्धं भारतीयदलेन विजयार्जनेन सह स्वायत्तीकृता। एतेन विजयेन सहैव स्पर्धात्रयं विजित्य शृङ्खलायां लब्धं भारतेन अजेयम् अग्रत्वम्। साम्प्रतं वार्ताः विस्तृते कृताः। प्रतीक्षमाणं साधारणार्थसङ्कल्पपत्रम् अद्य लोकसभायां प्रस्तुतं भवेत्। वित्तमन्त्रिपदासीना निर्मला सीतारामन्वर्या अद्य स्वपक्षतः अष्टमम् अर्थसङ्कल्पपत्रं प्रस्तुयात्। पूर्वं लोकसभायां ततः राज्यसभायाम् अपि असौ अर्थसङ्कल्पपत्रमेतत् प्रस्तुयात्। वस्तुतः मोदीप्रशासनस्य तृतीय कार्यकालावधौ प्रथमं पूर्णम् अर्थसङ्कल्पपत्रम् एतत् स्यात् इति सर्वैः अवधेयम्। तावत् ह्यः ऐषमः अर्थसङ्कल्पसत्रस्य प्रथमे दिने राष्ट्रपतेः सम्बोधनात् पश्चात् केन्द्रीय वित्तमन्त्रिपदासीना निर्मला सीतारामन्वर्या ऐषमः आर्थिकसर्वेक्षणं लोकसभायां प्रस्तुतवती। आर्थिकसर्वेक्षणस्य प्रस्तुत्या एतया संसदि प्रतिवर्षम् अर्थसङ्कल्पसत्रस्य आधिकारिकः समारम्भः जायते। वस्तुतः आर्थिकसर्वेक्षणमीदृशं देशस्य वर्तमानकालिक्याः आर्थिकस्थितेः भविष्यत्कालिकस्य दृष्टिविशेषस्य च व्यापकसमीक्षां प्रस्तौति। सर्वेक्षणस्य एतस्य प्रस्तुतिपूर्वलेखनम् आर्थिकप्रकरणानां विभागीयैः मुख्यार्थिकपरामर्शकस्य वी अनन्तनागेश्वरन् इत्यस्य मार्गदर्शनेन जातमस्ति। वस्तुतः आर्थिकसर्वेक्षणमाध्यमेन प्रशासनं देशस्य वित्तीयस्थितिविषये आजीविका महार्घता विकासगतसंरचनादिसमाश्रितैः आकलनविशेषैः प्रतिवेदनमात्रं प्रस्तौति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या ह्यः संसदि संयुक्ताधिवेशनमयम् ऐषमः अर्थसङ्कल्पसत्रं समबोधयत्। स्वीयसम्बोधनक्रमे दिव्यस्य भव्यस्य च महाकुम्भस्य वैशिष्ट्यमसौ भक्तेः समर्पणस्य उत्सवत्वेन हि समवर्णयत्। तदनुसारेण महाकुम्भपर्व वस्तुतः सांस्कृतिकपरम्पराणां सामाजिकजागरणस्य अपि उत्सवः इति ध्यातव्यमस्ति। यत् भारतस्य जगतः च कोटिशः भक्ताः प्रयागराजं समागत्य सभक्तिसङ्गमतटे पुण्यावगाहनं साधयन्तः सन्ति। राष्ट्रपतिः तावत् मौन्यमावस्यादिने जातायाः दुर्घटनायाः विषये खेदं प्राकटयत् अथ आहतानां समेषां शीघ्रतरस्वास्थ्यसमर्जनाय अपि प्रार्थयत्। देशे प्रवर्धमानस्य प्रविधिगतस्य संसारस्य प्रशंसां विधाय राष्ट्रपतिः अवदत् यत् भारतं प्रविधिक्षेत्रे बृहदुपलब्धीनां पञ्जीकरणं करोति इति। राष्ट्रपतिः प्रत्यपादयत् यदस्माकम् उद्देश्यं वैश्विके पटले अभिनवशक्तिकेन्द्रत्वेन भारतस्य समुपस्थापनमस्ति इति। 10,000 करोड़ रुपया के लागत से विज्ञान धारा योजना के तहत विज्ञान एवं प्रौद्योगिकी में इनोवेशन को बढ़ावा दिया जा रहा है। आर्टिफिशियल इंटेलिजेंस के क्षेत्र में भारत के योगदान को आगे बढ़ाते हुए इंडिया एआई मिशन प्रारंभ किया गया है।
राष्ट्रीय क्वांटम मिशन से भारत इस फ्रंटियर टेक्नोलॉजी में दुनिया के अग्रणी देशों की पंक्ति में स्थान बना सकेगा। राष्ट्रपतिः संयुक्तार्थसङ्कल्पसत्रगते स्वीये सम्बोधने एतदपि न्यरूपयत् यत् देशस्य युवानः स्वीयोद्यमारम्भतः अन्तरिक्षक्षेत्रं यावत् देशस्य कीर्तिं प्रवर्धयन्तः सन्ति। अथ भारतं साम्प्रतं तु कृत्रिमबुद्धिमत्ताक्षेत्रे अपि सम्पूर्णजगते नूतनमार्गं प्रशस्तं करोति इति। आज देश में 1.5 लाख से अधिक स्टार्टअप है जो इनोवेशन के स्तंभ के रूप में उभर रहे हैं। 1000 करोड़ रुपया की लागत से स्पेस सेक्टर में वेंचर कैपिटल फंड की शुरुआत की गई है। यूएस वर्ल्ड फ्यूचर स्किल इंडेक्स 2025 में भारत विश्व में दूसरे नंबर पर पहुंच गया है। यानी फ्यूचर ऑफ वर्क श्रेणी में एआई और डिजिटल टेक्नोलॉजी अपनाने में भारत दुनिया को रास्ता दिखा रहा है। इतः पूर्वं प्रधानमंत्री नरेंद्र मोदी अर्थसंकल्पसत्रस्य समारम्भक्रमे देवीं लक्ष्मीं नमस्कृत्य सर्वेषां समृद्ध्यर्थं प्रार्थनां विहितवान्। देशवासिनां समेषां सामूहिकप्रयत्नेन एव विकसितभारतस्य लक्ष्यं प्राप्तुं शक्यते इति न्यरूपयन् प्रधानमन्त्री स्वसङ्कल्पपूरणार्थं समेषाम् आह्वानं कृतवान्। अथ च एतस्मिन् समये वैदेशिकहस्तक्षेपस्य सामुख्यं राष्ट्रेण न कृतम् इत्यपि ससन्तोषमसौ स्वभावं विशदितवान्। शायद 2014 से लेकर अब तक शायद ये पहला पार्लियामेंट का सत्र है कि जिसके 1-2 दिन पहले कोई विदेशी चिंगारी नहीं प्रगटी है। विदेश में से आग लगाने की कोशिश रही हुई है। 10 साल से यानी 14 से देख रहा हूं, हर सत्र के पहले शरारत करने के लिए लोग तैयार बैठते थे और यहां उसको हवा देने वालों की कोई कमी नहीं है। ये पहला सत्र मैं पिछले 10 साल के बाद देख रहा हूं कि जिसमें किसी भी विदेशी कोने से कोई चिंगारी नहीं हुई। प्रधानमन्त्रिणा उक्तं यत् स्वकीये तृतीय कार्यकाले तदीय प्रशासनं सर्वतोमुखविकासाय अभियानानुगुणम् अग्रे प्रवर्धते। असौ अवदत् यत् सकलजनसहभागितया एव सर्वे परिवर्तनं द्रष्टुं शक्नुवन्ति। प्रधानमन्त्रिणा उक्तं यत् एतस्मिन् सत्रे नारीभ्यः जीवनम् इतोपि सम्माननीयं स्यात्, तदर्थं महत्त्वपूर्णाः निर्णयाः विधास्यन्ते इति। दिल्ली विधानसभा निर्वाचनानुगुणं सर्वैः दलैः सवेगं प्रचारकार्यम् एषु दिवसेषु क्रियमाणमस्ति। अत्र त्रयाणां प्रमुख राजनीतिकदलानां वरिष्ठनेतारः मतदातृवर्गं स्वपक्षे विधातुं व्यस्ताः सन्ति। एतस्मिन् क्रमे ह्यः एव भाजपा इत्येतद्दलपक्षतः प्रधानमन्त्रिणः नरेन्द्रमोदिनः द्वितीया निर्वाचनसभा दिल्ल्याः द्वारकाक्षेत्रे जाता। ज्ञातव्यमस्ति यत् प्रायः 32 वर्षपूर्वमेव भाजपा इत्येतस्य दलस्य दिल्ली विधानसभा निर्वाचने विजयः जातः आसीत्। दिल्ल्याः 7 विधानसभासन्दार्थं तावत् मतदानम् एकस्मिन्नेव चरणे फेब्रुवरी मासस्य 5 दिनाङ्के अनुष्ठास्यते। ततः निर्वाचनपरिणामघोषणा फेब्रुवरी मासस्य एव 8 दिनाङ्के विधास्यते। दिल्ल्यां विधानसभा निर्वाचनात् पूर्वम् आम आदमी पार्टी इत्यस्मिन् दले आघातः जातः। दलस्य 7 विधायकाः युगपत् त्यागपत्रं प्रदत्तवन्तः। एते भ्रष्टाचारसंलग्नतार्थं केजरीवाल प्रशासनं भृशम् अधिक्षिप्तवन्तः। प्रदूषित यमुना जल विषयकं स्ववक्तव्यं प्रमाणयतु इति निर्वाचन आयोगस्य आदेशानुगुणं दिल्ल्याः पूर्व मुख्यमंत्री आम आदमी पार्टी इत्यस्य च दलस्य राष्ट्रीय संयोजकः अरविंद केजरीवालः ह्यः निर्वाचन आयोग कार्यालयं प्राप्तवान्। तत्र असौ स्वपक्षतः उत्तरपत्रं निर्वाचन आयोगे समर्पितवान्। केजरीवालः मुख्य निर्वाचन आयुक्ताय राजीव कुमाराय लिखिते पत्रे स्पष्टीकृतवान् यत् मम चिन्ता मात्रं तु दिल्ली जनानां स्वास्थ्यगता सुरक्षा अस्ति, यदर्थमहं लोकतान्त्रिक
लोकतान्त्रिकसिद्धान्तानुसारेण युद्धं करिष्यामि इति निर्वाचनायोगस्य द्वितीयसूचनापत्रम् अवाप्य प्रत्युत्तररूपेण केजरीवालः सम्पूर्णमेतं विषयम् इतोपि राजनीतिपूर्णं विहितवान्। तेन हरियाणाराज्यस्य मुख्यमन्त्रिविरुद्धम् अपि अपराधप्रकरणस्य अङ्कनाय निर्वाचनायोगः अध्यर्थितः। निर्वाचनायोगेन तावत् उक्तं यत् एतस्मिन् विषये केजरीवालस्य उत्तरपत्रं परीक्ष्य तदाधारितः विनिर्णयः अस्माभिः करिष्यते इति। ध्यातव्यमस्ति यत् यमुनाजलप्रदूषणविषये हरियाणाराज्यविरुद्धं केजरीवालस्य आरोपम् अपहर्तुं भाजपा इत्येतेन दलेन निर्वाचनायोगः निवेदितः आसीत् तथा तदनु निर्वाचनायोगेन पृष्टमासीत् यत् यमुनाजले विषं कुत्र प्राप्तम् इति केजरीवालपक्षतः सप्रमाणम् उपस्थापनीयम्, अन्यथा तदसङ्गतवक्तव्यम् आलक्ष्य तद्विरुद्धं यथा न्यायं निर्णेष्यते इति। भारते इंग्लैंड दलयोः मध्ये जायमानायाः क्रिकेट क्रीडायाः 20-20 प्रारूपपरायाः पञ्चस्पर्धा समन्वितायाः शृङ्खलायाः चतुर्थी स्पर्धा ह्यः पुणेनगरे इंग्लैंड दलविरुद्धं भारतीयदलेन विजयार्जनेन सह स्वायत्तीकृता। स्वकीये प्रथमपर्याये भारतीयं दलम् 81 धावनाङ्कान् अर्जितवत्। लक्ष्यमनुसरता तावत् इंग्लैंड दलेन 66 धावनाङ्काः एव अर्जिताः। एवं भारतेन 15 धावनाङ्कैः विजयं लब्ध्वा स्पर्धया सह अथ शृङ्खला अपि जिता। क्रिकेट क्रीडायाः महिलावर्गीयायाम् अन्तरेकोनविंशतिवर्षीयाणां विश्वचषकप्रतियोगितायां भारतीयदलेन उपान्त्यचक्रे ह्यः इंग्लैंड दलं पराजित्य तावत् रविवासरे समायोजयिष्यमाणे निर्णायके द्वन्द्वे स्वस्थानं सुनिश्चितमस्ति। प्रतियोगितायाम् एतस्याम् एकैकशः प्रभुत्वं जयं समर्ज्य भारतीयं दलं दक्षिणाफ्रीकादलविरुद्धं क्रीडितुं सर्वथा सिद्धमस्ति। प्रियाः वार्तावली वीक्षकाः, वार्तावल्याः 870-400 संख्याकः अङ्कः भवद्भिः संस्कृतानुरागिभिः अर्थसङ्कल्पपत्रप्रस्तुतेः पश्चात् सम्बद्धानाम् अन्येषां कार्यक्रमाणां कारणात् अद्य सायं 6:30 प्रत्युत वार्तावल्याः पुनः प्रसारणार्थं निर्धारिते काले अर्थात् श्वः प्रातः 7:30 एव द्रष्टुं शक्येत इति वयं सविनयं सूचयामः। तावत् पश्यतु एतदङ्कसम्बद्धं लघुप्रचारचलच्चित्रम् एतत्। तत्परम् यत्र विश्वं भवत्येकनीडं निश्चितरूपेण प्रयागरूपे एकस्मिन् नीडे समग्रं विश्वम् अति लघुरूपेण दृश्यते। परम्परा पातकहारी वेणी श्रीमत्प्रयागे जयति त्रिवेणी। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।